निरञ्जनाय विद्महे निरपाशाय धीमहि तनो श्रीनिवास प्रजोतया नमो वेङ्कटेशाय श्रीवल्सन् मणिकौस्तुभं च मकुडम् कयूरमुद्राङ्गितम् िभ्राणां वरदं चतुद्भुजधरम् पीताम्बरोसितम् मे कश्यामतनुं प्रसन्नवदनं भुल्लारविन्देक्षणम् ध्यायेत् वेङ्कडनायकम् हरिरमादिशम् सुरेर्वेङ्गडात्रिसमं स्थानं ब्रह्माण्डे नास्ति किञ्चनम् वेङ्कटेशसमोदेवो न भूतो न ना भविष्यति नारायणो कृपासागर अच्युताय माधवो मधुसूदनश्रीधरभाग्यवन्तो नमस्कारम् ॐ श्रीवेङ्कटेशाय नमः ॐ श्रीनिवासाय नमः ॐ लक्ष्मीपदये नमः ॐ नामयाय नमः ॐ अमृताय नमः ॐ जगद्वन्द्याय नमः ॐ गोविन्दाय नमः ॐ शाश्वताय नमः ॐ प्रभवे नमः ॐ शेषादनिलयाय नमः ॐ देवाय नमः ॐ केशवाय नमः ॐ मधुसूदनाय नमः ॐ अमृताय नमः ॐ माधवाय नमः ॐ कृष्णाय नमः ॐ श्रीहर नमः ॐ ज्ञानपराय नमः ॐ श्रीवत्सवक्षसे नमः ॐ सर्वेशाय नमः ॐ गोपालाय नमः ॐ पुरुषोत्तमाय नमः ॐ गोपीश्वराय नमः ॐ परज्योतिषे नमः ॐ वैकुण्ठपदये नमः ॐ अव्ययाय नमः ॐ सुधातनवे नमः ॐ यादवेन्द्राय नमः ॐ नित्ययौवनरूपवदे नमः ॐ चतुर्वेदात्मकाय नमः ॐ विष्णवे नमः ॐ अच्युताय नमः ॐ पत्मिनीप्रियाय नमः ॐ धरापतये नमः ॐ सुरपतये नमः ॐ निर्मलाय नमः ॐ देवपूजिताय नमः ॐ चतुर्भुजाय नमः ॐ चक्रधराय नमः ॐ त्रिधाम्ने नमः ॐ त्रिगुणाश्रयाय नमः ॐ निर्विकल्पाय नमः ॐ निष्कळङ्गाय नमः ॐ निरातङ्गाय नमः ॐ निरञ्जनाय नमः ॐ निराभासाय नमः ॐ नित्यतृप्ताय नमः ॐ निर्गुणाय नमः ॐ निरुपद्रवाय नमः ॐ गदाधराय नमः ॐ शार्ङ्गपाणये नमः ॐ नन्दकिने नमः ॐ शङ्खधारकाय नमः ॐ अनेकमूर्तये नमः ॐ अव्यक्ताय नमः ॐ कडिहस्ताय नमः ॐ वरप्रदाय नमः ॐ अनेकात्मने नमः ॐ दीनबन्धवे नमः ॐ आर्तलोकाभयप्रदाय नमः ॐ आकाशराजवरदाय नमः ॐ योगिहृत्पद्ममन्दिराय नमः दामोदराय नमः ॐ जगत्पालाय नमः ॐ पावज्ञाय नमः ॐ भक्तवत्सलाय नमः ॐ त्रिविक्रमाय नमः ॐ शिंशुमाराय नमः ॐ जडामकुडशोभिताय नमः ॐ शङ्कमद्युल्लसन्मजुकराय नमः ॐ किङ्गिण्याढ्याकरण्डकाय नमः ॐ नीलमेखश्यामतनवे नमः ॐ बिल्वपत्रार्चनप्रियाय नमः ॐ जगद्व्यापिने नमः ॐ जगत्कर्त्रे नमः ॐ जगत्साक्षिणे नमः ॐ जगत्पदाय नमः ॐ चिन्तितार्थप्रदायकाय नमः जिष्णवे नमः ॐ दार्हाय नमः ॐ दशरूपव नमः ॐ देवकीनन्दनाय नमः ॐ श नमः ॐ हयग्रीवाय नमः ॐ जनार्दनाय नमः ॐ कन्याश्रवणतारेज्याय नमः ॐ पीताम्बरधराय नमः ॐ अनखाय नमः ॐ वनमालिने नमः ॐ पद्मनाभाय नमः ॐ मृगयासक्तमानसाय नमः ॐ अश्वरूढाय नमः ॐ खधारिणे नमः ॐ धनार्जनसमुत्सुकाय नमः ॐ घनस्सारलसन्मद्यकस्तूरितिलगोज्वलाय नमः ॐ सच्चिदानन्दरूपाय नमः ॐ जगन्मङ्गलदायकाय नमः ॐ यज्ञरूपाय नमः ॐ यज्ञभोक्त्रे नमः ॐ चिन्मयाय नमः ॐ परमेश्वराय नमः ॐ परमार्थप्रदायकाय नमः ॐ शान्ताय नमः ॐ श्रीमदे नमः ॐ दुर्दण्डविक्रमाय नमः ॐ परात्पराय नमः ॐ परब्रह्मश्रीविभवे नमः ॐ जगदीश्वराय नमः